ॐ नमः शिवाय। अथ श्री रामकृत शंभुस्तुति। नमामि शंभुं पुरुषं पुराणं, नमामि सर्वज्ञम् अपारभावम्, नमामि रुद्रं प्रभुम् अव्ययन्तं, नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं, उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं, नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं, नमामि विश्वोद्भवबीजरूपं, नमामि विश्वस्थितिकारणं तं, नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं, नमामि नित्यं क्षरमक्षरं तं, नमामि चिद्रूपं ममेयभावं, त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य, भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां, नमामि सोमेशं उमेशमादौ। नमामि वेदत्रयलोचनं तं, नमामि मूर्तित्रयवर्जितं तं, नमामि पुण्यं सदसद्व्यतीतं, नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं, नमामि रूपाणि बहूनि धत्ते, यो विश्वगोप्ता सदसत्प्रणेता, नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं, तथागतिं लोक सदाशिवोजः, आराधितो यस्य ददाति सर्वं, नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वरं स्वतन्त्रम्, उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं, पुत्रप्रियं तं शिरसा नमामि। नमामि देवो भवदुःखशोकविनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमिड्यम्, उमाधवं देवं वरं नमामि। नमामि अजादिशपुरन्दरादि सुरासुरैः अर्चितपादपद्मं, नमामि देवी मुखवादनानां इच्छार्थमक्षीकृतयं जयचेत्। पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पं विविधैश्च मन्त्रैः, अन्नप्रकारैः सकलोपचारैः, सम्पूजितं सोमम् अहं नमामि। पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पं विविधैश्च मन्त्रैः, अन्नप्रकारैः सकलोपचारैः, सम्पूजितं सोमम् अहं नमामि। इति श्री ब्रह्मपुराणे श्री रामकृत शंभुस्तुति। भीमस्यापि रणे बन्धो, मुने अपि मतिभ्रमं, यदि शुद्धं अशुद्धं वा मम दोषो न विद्यते।